श्री सर्वैश्वर्यप्रदलक्ष्मी कवचम् श्रीमधुसूदन उवाच। गृहाण कवचं शक्र सर्वदुःखविनाशनम् परमैश्वर्यजनकम् सर्वशत्रुविमर्दनम् ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत् मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम् ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम् ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच। गृहाण कवचं शक्र सर्वदुःखविनाशनम् परमैश्वर्यजनकं सर्वशत्रुविमर्दनम् ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत् मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम् ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम् ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं
सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ
स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन, तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः, शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं, परमेश्वर्यजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते, यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः, सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा, सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा, कण्ठं पातु हरिप्रिया, नासिकां पातु मे लक्ष्मीः, कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया, जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः, पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं, सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः, कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन, तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः, शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं, परमेश्वर्यजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते, यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः, सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा, सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा, कण्ठं पातु हरिप्रिया, नासिकां पातु मे लक्ष्मीः, कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया, जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः, पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं, सर्वैश्वर्यप्रदं नाम
कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै
स्वाहा मां पातु सर्वतः इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं परमैश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत् मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम् ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम् ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं परमैश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत् मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम् ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्
ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः इति ते कथितं वत्स। सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं परमैश्वर्यजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरा। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तिता। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतो। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतो। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः इति ते कथितं वत्स। सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं श्रवयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीं सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीब्रह्मवैवर्ते इन्द्रं प्रति हरिणोपदिष्टं लक्ष्मीकवचं लक्ष्म्यार्पणमस्तु।